नीरोदन्वत्प्रदेशे शुचिमनिविलसत्सैकते मौक्तिकानां मालासुप्तासनस्तत्स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैः मुक्तपीयूषवर्षैः आनन्दीनः पुनीयाद्धरिनलिनगदा शङ्खपालिर्मुकुन्दः भूपादौ यस्य नाभि व्यदसुरनिलचन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोर्यौ मुखमपि दहनो यस्य वासेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्ये चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिवृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं हरिः ओम् ధ్యానం అన్నమాట విష్ణు సహస్రనామం కన్నా ముందు